स्वागतम शुभ स्वागतम सर्वेभ्य छात्रेभ्य अत्र षष्ठ कक्षायाः द्वितीयः पाठः आकारान्त स्त्रीलिङ्गशब्दाः इति द्वितीय पाठस्य अभ्यासं कुर्वन्तः स्मः। माय डियर स्टूडेंट्स, वेलकम टू सिक्स्थ क्लास संस्कृत सेकंड लेसन। इट इज आकारांत स्त्रीलिंग फॉर विच वी आर डूइंग द एक्सरसाइजेस। सो वी हैव कंप्लीटेड द फर्स्ट एक्सरसाइज, दैट इज उच्चारणम कुरुता, दैट मीन्स क्लियर प्रोनाउंसिएशन। सेकंड वन, चित्राणि दृष्ट्वा पदानि उच्चारयत। लुक एट पिक्चर एंड स्पेल द वर्ड्स। नेक्स्ट, वर्ण संयोजनम कृत्वा पदम कोष्ठके लिखता। जॉइनिंग दीज लेटर्स यू शुड मेक ए फ्रेम द वर्ड। सो दिस वन आल्सो वी हैव कंप्लीटेड। नेक्स्ट एक्सरसाइज वाज यू हैव टू लुक एट द वर्ड। पदानां वर्ण विच्छेदं संपादयत। लुक एट द वर्ड एंड एक्सपैंड देम। वी हैव कंप्लीटेड दिस टू। नेक्स्ट, we have completed look at the pictures। चित्रं दृष्ट्वा संस्कृत पदं लिखता। looking at the picture write the sanskrit word for these pictures। this also we have completed। next we have come to know that आकारांत स्त्रीलिंग शब्द is in ekavachana dvivachana bahuvachana singular dual and plural form। this is the speciality of sanskrit language where we have got dual and singular dual and the plural form। we have completed this too। and today we will come to know the connection between the subject and the verb। subject and the verb, so always you must remember that if the subject is in the singular, the verb also will be in the singular। so today the blanks are given for the subject। looking at the verb you have to choose which subject adds for this। and we have come to know that लता लते लताः। लता एकवचनम्, लते द्विवचनम्, लताः बहुवचनम्। लता पठति, लते पठतः, लताः पठन्ति। वी हैव लर्नड इट, सो दैट्स व्हाई वी हैव टू नो द शब्द एज वेल एज क्रियापद वेरी वेल। For example, see here, patati is given। patati is ekavachana, that's why balika ekavachanam, balikah bahuvachanam। so patati iti kriya pada is in ekavachana, that's why we will choose balika, not the balikah। evameva atra idanim abhyasam patama। dash charatah, अजाह अजे, चरति चरतः चरन्ति, चरतः इति द्विवचनम् अस्ति। अजा अजे अजाह, अत्र अजाह इति बहुवचनम्, अजे इति द्विवचनम् अस्ति, तस्मात् अजे चरतः, अजे चरतः इति शुद्धं भवति। डैश संति, अस्ति स्तः संति, संति इति बहुवचनम्। द्विचक्रिका, द्विचक्रिके, द्विचक्रिकाः, द्विचक्रिका एकवचनम्, द्विचक्रिके द्विवचनम्, द्विचक्रिकाः इति बहुवचनम्। अत्र संति इति बहुवचनम्, अतः द्विचक्रिकाः is the right answer। dash chalati,
चलती चलतः चलंती, चलति इति एकवचनम्। तस्मात् नौके इति द्विवचनम्, नौका इति एकवचनम्। नौका नौके नौकाः, नौका चलति। किं भवति उत्तरम्? नौका चलति इति उत्तरं शुद्धम्। अस्ति डैश अस्ति, अस्ति इति एकवचनम्। अस्ति स्तः सन्ति इति भवति। सूचिके इति द्विवचनम्, सूचिका एकवचनम्। सूचिका अस्ति इति शुद्धं भवति। अनन्तरम् उत्पतन्ति, अत्र पश्यतु, उत्पतन्ति इति बहुवचनम् अस्ति। मक्षिकाः बहुवचनं, मक्षिके इति द्विवचनं, तस्मात् मक्षिकाः उत्पतन्ति इति भवति। अजेचरतः द्विचक्रिकाः सन्ति, नौका चलति, सूचिका अस्ति, मक्षिकाः उत्पतन्ति इति शुद्धं रूपं भवति। यदि संशयः अस्ति चेत् इदानीं दृष्ट्वा लिखन्तु। अजे चरतः द्विचक्रिकाः सन्ति, नौका चलति, सूचिका अस्ति, मक्षिकाः उत्पतन्ति, मक्षिकाः उत्पतन्ति इति भवति। पुनः एकवारं पठामः। कोष्ठकात् उचितं शब्दं चित्वा वाक्यं पूरयता। डैश चरतः, अजे चरतः। डैश सन्ति, द्विचक्रिकाः सन्ति। डैश चलति, नौका चलति। डैश अस्ति, सूचिका अस्ति। डैश उत्पतन्ति, मक्षिकाः उत्पतन्ति, मक्षिकाः उत्पतन्ति। अत्र पश्यन्तु, अजः चरति एकवचनम्, अजे चरतः द्विवचनम्, अजाः चरन्ति बहुवचनम्। द्विचक्रिका अस्ति, द्विचक्रिके स्तः, द्विचक्रिकाः सन्ति। नौका चलति, नौके चलतः, नौकाः चलन्ति। सूचिका अस्ति, सूचिके स्तः, सूचिकाः सन्ति। मक्षिका उत्पतति, मक्षिके उत्पततः, मक्षिकाः उत्पतन्ति। एवम् एकवचनं, द्विवचनं, बहुवचनं वयं ज्ञात्वा एवं पठामः। अनन्तर अभ्यासं पश्यामः। इदानीं सर्वनामशब्दं सा, ते, ताः इत्येतेभ्यः उचितं सर्वनामपदं चित्वा रिक्तस्थानानि पूरयता। सा, शी, ते, बोत् दे, बोत् आफ् देम्, ताः आल ऑफ देम। सा एकवचनम्, ते द्विवचनम्, ताः बहुवचनम्। लता सा लता, लते ते लते, लताः ताः लताः। सा एकवचनम्, ते द्विवचनम्, ताः बहुवचनम्। सा बालिका, ते बालिके, ताः बालिकाः इति भवति। ताः बालिकाः इति भवति। पुनरेकवारं पश्यामः। लता अस्ति, सा अस्ति। महिलाः धावन्ति, धावन्ति महिलाः। अत्र किमस्ति? बहुवचनम् अस्ति। सा एकवचनं, ते द्विवचनं, ताः बहुवचनं, महिलाः बहुवचनम्, अतः ताः धावन्ति। सुधा वदति, सुधा एकवचनं, सा वदति। जवनिके दोलतः, जवनिका एकवचनं, जवनिके द्विवचनं, अतः ते दोलतः।
पिपीलिकाः चलन्ति, पिपीलिका, पिपीलिके, पिपीलिकाः, पिपीलिकाः इति बहुवचनम्, अतः ताः चलन्ति। चटके कूजतः, चटका, चटके, चटकाः, चटके इति द्विवचनम्, अतः ते कूजतः इति भवति। महिलाः धावन्ति, ताः धावन्ति। सुधा वदति, सा वदति। जवनिके दोलतः, ते दोलतः। पिपीलिकाः चलन्ति, ताः चलन्ति। चटके कूजतः, ते कूजतः। एवं भवति। इदानीम् उत्तराणि पश्यामः। पश्यन्तु, लता सा, महिलाः ताः, सुधा सा, जवनिके ते, पिपीलिकाः ताः, चटके ते इति भवति। एवं वयं ज्ञातवन्तः सर्वनामशब्दाः। लता, लते, लताः इति नामपदम्, आकारान्तस्त्रीलिङ्गशब्दाः। आकारान्तस्त्रीलिङ्गशब्दस्य सर्वनामशब्दः अस्ति, तत् शब्दः स्त्रीलिङ्गे। सा, ते, ताः। सा इति एकवचनं, ते इति द्विवचनं, ताः इति बहुवचनं भवति। सो वन्स् अगेन् वी विल् रीकेप्चुलेट् वाट् वी हाव् लर्न्ड् टुडे। वी हाव् लर्न्ड् टु एक्ससैजस् टुडे, इस् इट्? दिस् वास् द प्रीवियस् वन्। टुडे वी हाव् स्टार्टेड् फ्रम् हियर्। कोष्टकात् उचितं शब्दं चित्वा वाक्यं पूरयताम्। डेश् चरतः, अजय चरतः। डेश् सन्ति, द्विचक्रिकाः सन्ति। डेश् चलति, नौका चलति। डेश् अस्ति, सूचिका अस्ति। डेश् उत्पतन्ति, मक्षिकाः उत्पतन्ति। द आन्सर्स् आर् गिवन् हियर्। अजय चरतः, द्विचक्रिकाः सन्ति, नौका चलति, सूचिका अस्ति, मक्षिकाः उत्पतन्ति। नेक्स्ट्, सर्वनामपदानाम् उपरि। महिलाः धावन्ति, डेश् धावन्ति। सुधा वदति, डेश् वदति। जवनिके दोलतः, डेश् दोलतः। पिपीलिकाः चलन्ति, डेश् चलन्ति। चटके कूजतः, डेश् कूजतः। इत्यस्य उत्तरं ताः धावन्ति, महिलाः धावन्ति, ताः धावन्ति। सुधा वदति, सा वदति। जवनिके दोलतः, ते दोलतः। पिपीलिकाः चलन्ति, ताः चलन्ति। चटके कूजतः, ते कूजतः। लैक् दिस् वी मस्ट् नो वाट् इस् द नौन् अण्ड् दीस् आर् आल् द प्रनौन्। प्रनौन्स् आर् वेरि डिफ्रेण्ट् फ्रम् पुल्लिङ्ग, स्त्रीलिङ्ग अण्ड् नपुंसकलिङ्ग। सो दीस् आर् द एक्ससैजस् दट् वी आर् गोयिङ्ग् टु डू। सो सम् आफ् यू डोण्ट् अण्डर्स्टाण्ड्, यू विल् बि रिपीटिङ्ग्। इफ् यू डोण्ट् अण्डर्स्टाण्ड्, यू विल् बि रिपीटिङ्ग्, नाट् दट् यू हाव् टु अण्डर्स्टाण्ड् इट् थरोलि। सो इन् द नेक्स्ट् क्लास् वी विल् फिनिश् दीस् एक्ससैजस् आफ् दि सेकेण्ड् चाप्टर्। भवतु शुभदिनं, भवतु अनुदिनं, गृहे एव तिष्ठन्तु, स्वस्थाः जीवन्तु। मै डियर् बाय्स्, हेव् ए नैस् डे, स्टे होम्, स्टे सेफ्। थेङ्क् यू वेरि मच्, धन्यवादाः।